एकदा एकः क्रूरः शृगालः एकः बकः च आसीत्। द्वौ प्रियमित्रे आस्ताम्। एकस्मिन् दिने शृगालः समीपे बसतः बकस्य रूपं दृष्ट्वा मनसि अहसत्, अपि च तस्य अपमानं कर्तुम् अचिन्तयत्। अतः सः तस्य गृहे रात्रिभोजनार्थं बकम् आहूतवान्। शृगालस्य प्रार्थनां बकः अङ्गीकृतवान्। तस्मिन् रात्रौ बकः शृगालस्य गृहं गतवान्। बकस्य बहु बुभुक्षा आसीत्। रात्रिभोजनाय शृगालः बकाय यूसम् अददात्, परन्तु सः यूसं स्थालिकायां परिवेशयति स्म। बकेन तस्य चञ्च्वा स्थालिकायाः यूसं खादितुं न शक्यते स्म। शृगालः तु सुलभतया पूर्णं यूसं भक्षितवान्। भवतः बुभुक्षा न अस्ति इति अहं मन्ये इति वदन् शृगालः बकस्य यूसम् अपि भक्षितवान्। बकः बुभुक्षितः दुःखितः च आसीत्, परन्तु सः शान्तः अभवत्, अगच्छत् च। अन्य एकदिने बकः तं शृगालं रात्रिभोजनार्थम् आहूतवान्। एतस्मिन् सन्दर्भे बकः शृगालस्य अत्यन्तं प्रियं मीनम् अददात्, परन्तु बकः मीनं दीर्घे कलशे अददात्। अतः शृगालेन कलशात् मीनं खादितुं न शक्यते स्म। तस्य दोषमपि अवगच्छति स्म। एतस्याः कथायाः द्वारा एतं विषयं वयं जानीमः। जीवने सदा सुकृतं कार्यम् एव कुर्वन्तु, चिन्तयतु अपि। ततः भवतः जीवने सद्घटनाः एव भविष्यन्ति।